ॐ ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं जं जं जीं जीं क्षीं क्षीं द्रां द्रां द्रीं द्रीं द्रवे द्रव। ॐ नमो हरते भगवते श्रीमते पवित्रजलाभिषेक्यामे स्वाहा। ॐ ह्रीं श्रीं विश्वाजी वीरान्ताञ्जले स्मृत्यामिति स्वाहा। ॐ ह्रीं श्रीं विश्वाजी वीरान्ताञ्जले स्मृत्यामिति स्वाहा। ॐ ह्रीं श्रीं विश्वाजी वीरान्ताञ्जले स्मृत्यामिति स्वाहा। ऐसे त्रिभुज की शांति मुद्रा को नमन जल से करें, जल से करें, मन से करें, अभिषेक जिनवर का करें। ऐसे त्रिभुज के शांति मुद्रा को नमन जल से करें, जल से करें, मन से करें, अभिषेक जिनवर का करें। ॐ ह्रीं श्रीमन्तं भगवन्तं कृपालसन्तं श्री विश्वादि महावीर पर्यन्त चतुर्विशन्ति तीर्थंकर परम देवम् आज्ञा मध्ये मध्ये लोके जम्बूद्वीपे भरतक्षेत्रे आर्यखण्डे भारत देशे गौतम बुद्ध नगर एक श्री शांतिनाथ दिगंबर जैन जिन चैत्यालय 2548 विनिर्माण संवासे मासान मुक्ते फागुन मासे कृष्णे पक्षे तृतीया तिथि शनिवार वासे पूर्णायक वेलयम श्री शांतिनाथाय शुभ संध्यारिका मुनियारिका श्रावक श्राविका सकल कर्मे चतुर्कलश जिन अभिषेक्ष्यामि स्वाहा। संशोधे पर्याभिशोध्या कर्पूरे समेचेते चन्दने जिनेन्द्र दो परिकोण्डे कुमेन विलेपं चारु करोमि भक्त्या। ॐ ह्रीमिति चन्दनं लेपनं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिभुवनपते सुगन्धे चन्दनाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिभुवनपते सुगन्धे चन्दनाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिभुवनपते सुगन्धे चन्दनाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिभुवनपते मौसमी रसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिभुवनपते मौसमी रसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिभुवनपते मौसमी रसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिभुवनपते दाळिं रसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिभुवनपते दाळिं रसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिभुवनपते दाळिं रसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिभुवनपते नारिके रसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिभुवनपते नारिके रसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिभुवनपते नारिके रसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्री सुम्नः सुप्रदाय पुष्पवृष्टिं करोमि स्वाहा। ॐ नमः सिद्धेभ्यः श्री वीतरागाय नमः। ॐ नमो हरते भगवते श्रीमते पार्श्वतीर्थंकराय द्वादश गण परिवेशिकाय शुक्ल ध्यान पवित्राय सर्वज्ञाय स्वयंभुवाय सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रैलोके मही व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीर्याय त्रिलोक्य वंशकराय सत्य ज्ञानाय संत ब्राह्मणे धरेन्द्राय फणमंडले मंडिताय शेष्यारिका श्रावक श्राविका प्रमुख चतुर संघोपसर्ग विनाशनाय धाति कर्म विनाशनाय अघाति कर्म विनाशनाय अपवायम छिन्न छिन्न भिन्न भिन्न मृत्यु अतिकामम रतिकामम क्रोधम सर्वोपसर्ग सर्वविघ्नं सर्वभयं सर्वराजभयं सर्व अग्निभयं सर्वशत्रुभयं सर्वचौरभयं सर्वदुष्टभयं सर्वमर्गभयं सर्वमतमक्षकभयं। सर्वचक्रभयं सर्वपरमन्त्रछिन् सर्वशूलरोगं सर्वक्षयरोगं सर्वकुष्ठरोगं सर्वकुरुरोगं सर्वनरमारी सर्वगजमारीं सर्वमारीं सर्वगोमारी सर्वमहिषमारी सर्वधान्यमारीं सर्ववृक्षमारीं सर्वगुल्मारीं सर्वपत्रमारीं सर्वपुष्पमारीं सर्वफलमारीं सर्वराष्ट्रमारीं सर्वदेशमारीं सर्वविश्वमारीं सर्वबेतालशाकिनी भयं सर्ववेदनीयं सर्वमोहिनीयं सर्वकष्टकष्टकम्। ओम सुदर्शन महाराज मम चक्र विक्रम तेजो बल शौर्य वीर्यं शांति कुरु कुरु। सर्वजनानंदनम सर्वभव्यानंदनम सर्वगोकुलानंदनम सर्वग्राम नगर खेट करवट भटम पतन द्रोणमुख सौवाहानंदनम सर्वलोकानंदनम सर्वदेशानंदनम सर्वयजमानंदनम सर्वदुःखं हन हन दह दह पच पच कुट कुट शीघ्रं शीघ्रं यत् सुखं त्रिलोकेषु व्याधि व्यसन वर्जितम् अभ्यं क्षेमनुरोग्यं स्वस्तिरस्तु विधीरिते। शिवमस्तु कुलगोत्र धन धान्य सदास्तु। चंद्रप्रभु वासपूज्य मल्ली वर्धना पुष्पदंत शीतलनाथ मुनि सुव्रत नेमिनाथ पार्श्वनाथ इत्योभ्यो नमः। श्री शांतिरस्तु शिवमस्तु ज्योतिरस्तु नित्यारोग्यमस्तु सर्वेषां पुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु कुलगोत्र धन धान्य सदास्तु। श्री सधर्म बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं अरहं नमो संपूर्ण कल्याण मंगल रूप मोक्ष पुरुषार्थ च भवतु। ओम नमो हरते भगवते श्रीमते परिक्षीणेशेष दोष कल्मष दिव्य तेजो मूर्ते नमः। श्री शांतिनाथ शांतिकराय सर्व पाप प्रणाशनाय सर्व विघ्न विनाशनाय सर्व रोग सर्ग मृत्यु विनाशनाय सर्व परकृत शुद्रोपद्रव विनाशनाय सर्व शाम डामर विनाशनाय। ओम हां ह्रीं हों हों हां अस्य स्व स नमः। सर्वदेशाय चतुर्विधि सदश तत्त्वे सर्व विश्वस्य तथैव मम शांतिधारक मयंक जी सर्व शांति कुरु कुरु तुष्टि कुरु कुरु पुष्टि कुरु कुरु वषट स्वाहा। शांति शिरोधृत जिनेश्वर शासनां शांति निरंतर तपो भव भवितानां शांति कषाय जय जभृत भेवनां शांति स्वभाव महिनां मुपातनां संपूजकानां प्रतिपालकानां यतेन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञ करोत शांति भगवान जिनेन्द्र करोर शांतिं भगवान जिनेन्द्र करोर शांतिं भगवान जिनेन्द्र। नंदन तंदुल पुष्प चरु सुदीप सदूल फलाध के धवल मंगल गान रवा कुले जिन गृहे जिन नाथ महम यजे। ओम ह्रीं श्री प्रभुदेवाय शांतिधारा अभिषेकांते अनर्घ पद प्राप्ताय अनघम निर्मा स्वाहा। तयमितव विवाति शशाङ्किकान्ता मुच्चैस्ततं स्थगित भानुकर प्रताप मुक्ता फला प्रकर जाल वेदसोवं प्रख्यापया त्रिजगता परमेशरत्तम्। ॐ ह्रीं अष्ट प्रातिहार्य मध्ये छत्र स्थापयामि करोमि। कुन्दावदात चल चामर चारु शोभं विभ्राजते तव बपु कलदोत कान्तं उच्चैरसाङ्क शुचि निर्जरिवारिधारा मुच्चैस्तटं सुरगिरेर्विसात कोमम्। ॐ ह्रीं अष्ट प्रातिहार्य मध्ये चमर दब स्थापयामि करोमि। बल आठो शुचि चार ताको। करो, तुमको अपरो अवतार भवतर मोक्ष भर। 2400 सिरजन चंद आनंद कंद सही, पद जजत हरत भव बंध पावत मोक्ष वही। ओम ह्रीं विश्वादि वीरांत चतुर्विशंति गुरुब्दो अर्गुणवती गुणवती स्वाहा। सुज निर्मल नीर गंध सो अचत पुष्प चरुले मन हर्षा, दीप धूप फल अर्घ सुले कर नाचत ताल मृदंग बजा। श्री आदिनाथ जी के चरण कमल पर बल बल जाओ मन बचका, हे करुणा निधि भव दुख मेटो याते में पूजो कृपा। ओम ह्रीं श्री आदिनाथ जिनेन्द्राय अनर्घ पद प्राप्ताय अरुण प्राप्ति स्वाहा। सही आठो द्रव्य प्रीत आठो अंग नमो, पूजो अष्टम जिनमीत अष्टम अभिनि नमो। श्री चंदनाथ चंद चरण चंद लग, मन भज सज मंद आत्म ज्योति जग। ओम ह्रीं श्री जिनेन्द्राय अरुण प्राप्त अरुण वंदे स्वाहा। सवारी तुम जगडारी आनंद पारी जग प्यारी, तुम हो भवतारी करुणा धारी याते थारी शरणाणी। श्री शांत जनेश नवत चक्रेश ब्रसम चक्रेशम चक्रेशम हन हर चक्रेशम हे गुण देश दया मृकेशम मृकेशम। ओम ह्रीं शांतिनाथ जिनेन्द्राय अनर्घ प्राप्त अरुण प्राप्ति स्वाहा। मर्दन हेतु देव चर्चोपदान तव शीतल नाथ देव। ओम ह्रीं अहिंसा केंद्र श्रीलंका सीता श्री शीतलनाथ जिनेन्द्राय अनर्घ प्राप्त अरुण प्राप्त स्वाहा। आज मिलाए दरब अरग सजो बजो पूजो चरण रज भगत जो, जाते जगत सागर तरु शिव सात करत सनात सुब्रत नाथ मुनि गुण माल, तसु चरण आनंद वरत तारण तरण बिरद विशाल। ओम ह्रीं श्री अहिंसा केंद्र श्रीलंका सुब्रत नाथ जिनेन्द्राय अनर्घ प्राप्त अरुण स्वाहा। सुचंदन सुशीतल चंदन अक्षत अक्षत पुष्प चरु, उज्ज्वल दीपक धूप सुवासित श्रेष्ठ फलों का अर्घ करो। अष्ट द्रव्य का अर्घ समर्पण भक्ति भाव का अर्पण है, एक अलौकिक दर्पण के प्रति पूजा एक समर्पण है। स्वाहा। पुछे काम सुधा तम पाप भव भ्रमण दुखकारी, जीत चुके हैं आप जनेसर हुए सोए के। अष्ट द्रव्य का अर्घ छड़ा कर करते भक्ति समर्पित, द्रव्यों की क्या कथा हृदय हमारा अर्पित। ओम ह्रीं श्री शंकर लेणी स्वराय गोमय नदी तट सताय श्री नवीना जिनेन्द्राय नर स्वाहा। नीरगंध अक्षदान पुष्प चारु लीजिए, दीप धूप श्री फलादि आदि ते तजीजी, परसनाथ देव सेवे आप की करू सदा, दीजिए निवाक्ष मोक्ष भूलिए नहीं कदा। मोद धरो गुण गाओ भवदति पार, पूजत पाप हरो श्री वीर मात वीर सन्मति नायको, जय वर्धमान गुणधीर सन्मति दायको। ओम ह्रीं महावीर जिनेन्द्र अर्घ प्राप्त अर्घ स्वाहा। सहनारिपुरा गौ देश लगे पीछे, याते से पद को पाया, निज के गुण में पाने को प्रभु अर्घ सजो कर लाया। हे बाहुबली तुम चरणों में सन्मति ने आया। ओम ह्रीं श्री बावली जिनेन्द्र अर्घ प्राप्त अर्घ स्वाहा। तंदुल पुष्प चरु के सुदीप सुधूप फलार्घ के, धवल मंगल गाम रवा जिन गरे जिन सूत्रम एवं सम्यक दर्शन ज्ञान चार मोक्ष मार्ग इत्यादि स्वाहा। कारण लख कर जग के पद को छोड़ दिया, अनर्घ पद को पाने यति वर्ष से नाता जोड़ दिया। शांति सागर आचार्य गुरु के पद में अर्घ चढ़ाता हूँ, आत्म शांति पाने को चरणों में सबने शीश निभाता हूँ। ओम चक्रवर्ती चर चक्रवर्ती आचार्य श्री शांति सागर मुनिराज शांति स्वाहा। जिन वर जगती के ईश नवाते, शीत आत्महित काजा, अभिषेक करे जिन राजा। नंदीश्वर अनुपम जिन मंदिर जिन प्रतिमाएं अति सुंदर, भक्ति में झूमे इंद्र बजावे बाजा, अभिषेक करे जिन राजा। भर कलशों में जल ला करके सुरसुत गंध मिला करके सौधर्म इंद्र सिरदार सिंधु साजा अभिषेक करे दिन राजा। सब भक्त इंद्र संयोग करे इंद्राणी मंगल पात्र बर मुक्ता रत्नों सी भ्रष्ट लगे राजा अभिषेक करे जिन राजा। अभिषेक करे सुख मिलता है भक्ति कर्म मेल सब धुलता है सन्मत चित फल मिले आत्म सुख राजा अभिषेक करे जिन राजा। जिन वर जगती के ईस नवावे सीत राजा अभिषेक करे जिन राजा। अभिषेक करे जिन राजा। अभिषेक करे जिन राजा। जी के चरण पखारे हो जन्म जन्म के संचित पातक जन्म जन्म के संचित पातक तत्क्षण ही निर्वारे। मैंने प्रभु जी के चरण पखारे मैंने प्रभु जी के चरण पखारे हो प्रासुक जल के कलश श्री जन प्रासुक जल के कलश श्री जन प्रतिमा ऊपर डारे। मैंने प्रभु जी के चरण पखारे मैंने प्रभु जी के चरण पखारे। बीते रागे अरे हंत देव के बीते रागे अरे हंत देव के गूंजे जय जयकारे। मैंने प्रभु जी के चरण पखारे मैंने प्रभु जी के चरण पखारे। चरणाभुंजे से पर से करते ही चरणाभुंजे से पर से करते ही छाए हर से अपारे। मैंने प्रभु जी के चरण पखारे मैंने प्रभु जी के चरण पखारे। हो पावन तने मने नयने भये सबे पावन तने मने नयने भये सब दूरे भये अंधेरे। मैंने प्रभु जी के चरण पखारे मैंने प्रभु जी के चरण पखारे। हमने प्रभु जी के चरण पखारे सबने प्रभु जी के चरण पखारे।